सोदयात् प्रभृति कल्पनां विना। कल्पना इति तत्र विमर्शः एव कल्पना विकल्पः भवति। अविद्या संसर्गेण आश्यानतां प्राप्तः विमर्श एव भवति। विमर्श एव विकल्पः भवति। तो अस्य व्याख्याने हे अम्ब ते परावागरूपतो उपादानतया पश्यन्ति मध्यमा वैखरी इति स्वात्मभेदविलासरूपतया व्यवहारसौकर्यप्रदानाद् अनुगृह्णाति अणून् या सा अम्ब। तत्र अम्ब इति उक्ते अम्ब इत्यस्य अणु इति अर्थः कृतः। तत्र महत्पाण्डित्यम् अत्र वर्तते। अभिरवि लवि अभिशब्दे च अम्ब इति भौवादिकात् धातुः कर्तरी यच और टाप स्त्री प्रत्यये कृते सति अम्बार्थ नद्योर ह्रस्वः। नदी इति अम्बार्थ नद्यो ह्रस्वः नदी इति इत्यनेन तत्र अम्बितमे नदीतमे देवीतमे सरस्वती इति ऋचायां नदी इत्यस्य नाद संबंधी नादः भवति। नादात् मनः यद् भगवत्याः रूपं परिणतं तस्य तत्र रहस्यागमो पक्षे नादः तत्र स्वीक्रियते। तो कर्तरी अचि कर्तरी अचि टापी टाप अच और टाप इति प्रत्यये कृते सति अम्बार्थ नद्यो रस्वा तवया तडिदिव विद्युदिव पुनः पुनरवभासन प्रत्यवभासनशीला स्पंद वृत्ति लहरी स्वस्मिन् स्वयं उच्छलत्ता रूपा शक्ति। तो स्वयं स्वस्मिन् उच्छलत्ता स्वयं निस्तरंगः सन्नपि तत्र उच्छलत्ता भवति। उच्छलितं सर्वादो भवति उच्छलता उच्छलता उच्छलत उच्छलितम् एवं त्रिस्पन्द्रसाररीत्या अस्य उच्छलनं भवति त्रिप्रकारम्। तो स्वयं उच्छलत्ता रूपा शक्तिः सैव लोक प्रसिद्ध लहरी व लहरी क्रिया शक्तिः सा अक्रमं यथा स्यात् तथा स्वरूपं आस्थाय विलसन्ति परा नाम्नि वृत्तिरेव। तत्र परा नाम्नि यद् वृत्तिः त्रयो प्रहाणेन यावशिष्यते परा सा एव परा अत्र भगवत्याः रूपं वर्तते। सोदयात् प्रभृति कल्पनं विना स्पंद वृत्तिल हे अम्ब तवया स्पंद वृत्ति लहरी सा उदयात् प्रभृति कल्पनां विना विकल्पादि विकल्पादिकं रहिता विकल्परहिताः सा वृत्तिः तया वृत्त्या तया परात्मिकया वृत्त्या तिस्रभिः अर्थात् पश्यन्ति मध्यमा वैखरी इत्यादीनां परित्यागः भवति। परित्यागः यतो विवर्तत्वात् परा एव एतेषां रूपेण विवर्तते। अतएव तत्र अतत्कतो अन्यथा परिणामत्वात् पश्यन्ति मध्यमा परा इत्यादीन अधीत्य अत्र उज्जितक्रमात् अस्य परित्यागः नाम एतेषां रूपेण एतासां रूपेण इव परावाग् विवर्तते इति भावनादार्ढ्यम् एव अत्र अभिप्रेतम्। परित्यागः नाम एषां परित्यागः अत्र एक योग तारावली उपनिषद वर्तते। योग उपनिषद कुंडलिनी उपनिषदे तत्र एषां क्रमः वर्तते। विपरीतेन स्थगा भवेत्। परायाम् अंकुरी भूत्वा पश्यन्त्यां मुकुलीकृता मध्यमायां विकसिता मध्यमायां मुकुलिता मध्यमायां पल्लविता वैखर्यां विकसीकृता। एवं विपरीतेन स्थगा भवेत्। शब्दैरुच्चावचैर्नीचैर्भाषितोऽपि न लिप्यते। यः परा वाक् मात्रम् अन्यासां वाक् भेदान् परित्यज्य यः परावाची एव यः अवतिष्ठते परावाक् प्रत्यवमर्शात्मना प्रत्यवमर्शात्मिकायां परावाची यः अवस्थितः तस्य भवति। तस्य शब्दैरुच्चावचैर् नीचैर्भाषितोऽपि न लप्यते। तस्य वाङ्मयेन तस्य दोषः न भवति। वाक् विकृतिः तस्य तं न स्पृशति। अच्छा, अक्रमं यथा स्यात् तथा रूपमास्थाय विलसन्ति परा नाम्नि वृत्तिरेव। न हि स्वरूपे क्रमाक्रमवैलक्षण्याभिव्यञ्जनस्य कापि आवश्यकता।
तत्र पौर्वापर्येण भवति। कठोपनिषत् भाष्ये भगवता भाष्यकारेण एवमेव लिखितम्। स्वपरावभासनाभावात् स्वपरावभासन भेदस्य आत्मनि अभावात् तत्र परा नाम तत्र सुसंविदाकारः नाम न भवति किमपि। सुसंविदाकारः तर्हि एव भवति यत्र स्वपरावभेदः स्यात्। तत्र अखण्डैकरसाकारतया अवस्थिते आत्मनः सुसंविदाकारतया अवस्थितिर्भवति। तत्र स्वसंविदाकारः इति पदं न स्वीक्रियते अस्माकम् आचार्यैः। केवलं संविदाकार एव तत्र भवति। इहापि प्रकाशात्मना अवस्थितिरेव सत्क्रियते, न तु स्वप्रकाशात्मना। स्वप्रकाशात्मनः तत्रापि स्वप्रकाशात्मनः कश्चित् तत्र अनवस्थादोषः स्यात्। स्वयं स्वात्मानं प्रकाशयति, स्वतः तं यः प्रकाश आत्मानं प्रकाशयति तं कः प्रकाशयति। एवं अनवस्था चक्रापत्यादि दोषापत्तेः तत्र केवलं प्रकाशात्मा एव वेदांति मते स्वीकृतं, न तो स्वप्रकाशात्मा और स्वसंविदाकारः वा। इहापि ये व्याख्यात्रिणा महाभागेन लिखितं अक्रमं स्यात् तथा स्वरूपम् आस्थाय विरसन्ति न हि स्वरूपे क्रमाक्रम वैलक्षण्याभिव्यञ्जनस्य कापि आवश्यकता। स्वरूपे पौर्वापर्यं न भवति। स्वपरावभासकत्वाभावात् तत्र क्रमः उभयविधोऽपि क्रमः तत्र न भवति स्वरूपे। उद्योगावभासन चर्वण अलङ्गासादिकं तत्सर्वं भवति आत्मव्यतिरिक्ते। अलङ्ग्रासानन्तरं स्वात्मभेदेनाभ्युपगमे सति तदानीं भवति क्रमवैलक्षण्यं, क्रमाक्रमः। तस्य कापि स्वरूपे आवश्यकता नास्ति। भासात्मन भासनात्मना क्रमस्तु अपरप्रमात्रदृशा एव। देशकाल आकार व्यवहाराणां लोके एव संपर्क सदुपयोग संभवात् स्वरूपे तदुपयोगात् च। तो देश काल आकारक व्यवहाराणां, देश व्यवहारः, काल व्यवहारः, वस्तु व्यवहारः वा ये संपर्क सदुपयोग संभवात् तस्य संपर्कस्य कश्चित् तत्र उपयोगः नास्ति स्वरूपे। तत्र सजातीय विजातीय भेदाभावात् सद्वितीयत्वाभावात् तत्र स्वपरावभेदाभावात् अस्य कश्चित् उपयोगः नास्ति स्वरूपे। अनुपयोगाच्च स्वरूपतः शक्तिस्वरूपक्रमम् एव इति सर्वथा निर्विचिकित्सम्। क्यों जी भट्ट जी, सम्यक ज्ञायते, सम्यक अवबुध्यते। किंचित किंचिदायति तां किंचितायाति किंचिन्नायाति तर्ह्यपि उदयात् प्रभृति प्रलय पर्यन्तं सा शक्तिः काली कलनस्वरूपाभिः त्रिस्त्रिभिः पश्यन्ती मध्यमा वैखरीभिः उच्चिता रहिता। अत्र अस्य अर्थान्तर ऊहा अपि क्रियते। उदयात् प्रभृतिः प्रलय उदयात् प्रभृति युक्ते सति प्रलय पर्यन्तम्। यद्वा उदयात् प्रभृति उदय प्रभृति सोदयात् प्रभृति कल्पनं विना उदयात् प्रभृतिः सशिक्षोन्मेषम् आरभ्य यावत् तस्य बीजावस्थापनं प्रविलापनं यावत् सा एका एव शक्तिः सा भवति सकृत नित्या एव। अत्र सकृत पदस्य आगमिके प्रसंगे सकृत इति नित्यम् एव अर्थः भवति। सकृत इत्यपि नित्यं भवति और सकृतं नाम यदि द्वितीयवारं तस्य उदयः न भवति, एकवार एव उदयः भवति। कल्प्यते वैविध्यद्योतनाय अक्रमापि प्ररोहो अवभास्यते यया सा स्वतंत्रा विमर्शाख्या शक्तिः तां विना स्वसामर्थ्यम् आसाद्यतु परा अद्वया सा नित्यापि परापरभेदभाक्त्वं भजमाना न अनात्मना विलसति इति भावः। सा परा अद्वया अत्र परा परमेश्वरेण अविनाभावभूता और बहिर्मुख प्रसाद शब्दार्थयोः पार्थक्यतारतम्येन अपि सा किं भवति सा तस्य भेदभाक्त्वं भजमाना अपि। अत्र भेदः नाम
वस्तुतः शब्दार्थयोः एव भेदः अत्र अस्मिन् प्रसंगे समीचीनं प्रतीयते। सूक्ष्मावाङ्मनपायिनी सर्वथा संहृतक्रम शब्दार्थयोः क्रमः यत्र संहृतम् सा सूक्ष्मावाक् पश्यन्ति इति नामधेयः। सा पश्यन्ति सति अपि तत्र परायाः तत्र किं विवर्तत्वं यावत्तु न व्यभिचरति। परावाक् तत्र तं पश्यन्ति रूपम् एव आसाद्यते। परापरभेदभाक्त्वं भजमाना नानात्मना विलसति इति भावः तत्र हेतुः सकृद्विभातु यमात्मा इति श्रुतिः उदाह्रियते। सकृद्शब्दो अत्र नित्यपर्याय इति न तिरोहितं प्रेक्षावताम्। अथ इदानीं पूर्वोक्तमेव शक्तिस्वरूपं निष्कलं सृष्टिक्रमम् अनुरुध्य सकलत्वं भजदपि न स्वस्वरूपात् प्रच्यवत इति स्पष्टीकुर्वन् आह। अम्ब तत्र कलना पृथक् क्रिया अम्ब तत्र कलना पृथक् क्रिया सृष्टितः स्वपथगे क्रमे च या सृष्टितः सपथगे क्रमे च या तद्विरूपममलं तनुक्रमो तद्विरूपममलं तनुक्रमो उद्योगमुख्यचतुरुर्मिसिञ्सञ्चितम् उद्योगमुख्यचतुर्मिसञ्चितम् सञ्चितमिमन्ये कस्मिंश्चित् पाण्डुलिप्यां मातृकाक्षरे सिञ्चितम् इति पाठः अपि भविष्यति। तनुक्रम उद्योगमुख्य चतुरुर्मि सञ्चितम्। तो तव कलना तत्र अम्ब तत्र कलना तत्र पश्यन्त्यादि दशामापन्नाः पृथक्क्रिया सृष्टितः स्वपथगे क्रमे च या सृष्टितः सृष्टिम् आरभ्य स्थितिः संहारः और अनाख्या भाषाक्रमं यावत् स्वपथगे क्रमे च या तद्विरूपममलं तनुक्रमो तद्विरूपममलं तद्विलक्षणं यद् भगवत्याः स्वस्वरूपतया अवस्थितिः स्वरूप विरूपं तद् विरूपम् अमलं तनुक्रमो अमलं शुद्धं तत्र अक्रमः सृष्ट्यादि क्रमवर्जं यत् तस्य क्रमशरीरं भगवत्याः भवति मातुः क्रम उद्योगमुख्यचतुरुर्विसञ्चितम्। उद्योगः मुख्यं येषाम् उद्योग अवभासन चरवण अलङ्ग्रास उद्योगः मुख्यं क्रमाणां क्रमेषु प्रथमः उद्योगः भवति। तो चतुरुर्विसञ्चितम्। तो ये उद्योगः भवति अन्तःपरिस्पन्दः उद्योगः तदनन्तरम् अवभासनं तदनन्तरं भवति किं भवति चरवणं तदनन्तरम् अलङ्ग्रासः और हठपाकः। तो अस्य कृते शक्तिः कुतस्मात् आयाति? ये स्वयं उद्योगावभासति स्वयं तु न भवति। तस्य कृते या भगवती शक्तिरूपेण ऊर्मि संचितम् ऊर्मिः शक्तिः संचिता रक्षिताः सुरक्षिता तादृशी भगवत्याः तनुशरीरम् आसाद्य भगवती योगमुख्यं चतुः क्रमस्य संपादनाय भगवत्या शक्तिः शक्तेः सञ्चयः क्रियते। शक्तिसञ्चितम्। तत्र अम्ब शब्दार्थः पूर्वमुक्तम्। कि अम्ब इति अणुः अणु इति अस्मिन् अर्थे अम्ब इति प्रोक्तम्। अम्बः नाम नद्यो ह्रस्वः तव तडिदिव विद्युदिव पुनः पुनरवभासन प्रत्यवावभासनशीला स्पन्दवृत्तिलहरी सा तत्र तडिद्वत् तडिल्लेखात् तन्वीं तत्र तन्वी इति पदेन अणुः इत्यस्य इत्येव अर्थः साधितम्। अम्ब तत्र कलना पृथक्क्रिया हे अम्ब तत्र निष्कले तव स्वरूपे कलना पृथक्क्रिया इव सृष्टेः प्राक् स्वरूपं प्रकाश विमर्श सामरस्यापन्नं निष्कलम् इति सुस्थं तदुक्तं मालिनी विजयोत्तरे। या सा शक्तिर्जगत्धातुः कथिता समवायिनी इच्छात्वं तस्य सा देवी शिक्षोः प्रतिपद्यते सैकापि सत्यनेकत्वं यथा गच्छति तत्शृणु एवमेतदिति ज्ञेयं नान्यथेति सुनिश्चितं ज्ञापयन्ती जगत्यत्र ज्ञानशक्तिर्निगद्यते।
एका एव सती जगद्धातुः अर्थात् परमेश्वरस्य एका सती स्वयं परमेश्वरा विना भावभूता सती अपि तस्य इच्छायाः स्वातन्त्र्यशक्तिः स्वात्मानं स्वात्मानं कथं विभजति तत्र ज्ञानेच्छा क्रिया चितित् परा इत्यादि रूपं कथम् आसादयति इत्यत्र वर्णितं मालिनी विजयवार्तिके विजयोत्तरतन्त्रे। तो यदानीं ज्ञापयन्ति जगत्यत्र जगतः घटपटादीनां यत् ज्ञानहेतुभूताः घटस्य घटत्वं पटस्य पटत्वं यथा ज्ञायते यया शक्त्या ज्ञायते और ज्ञेयं नान्यथेति सुनिश्चितम् एवमेतत् स्पष्टघटावभासः अस्पष्टघटावभासः अस्पष्टघटावभासे तद्घटस्तद्घटः इत्यादि प्रत्ययः अध्यवसायात्मकः प्रत्ययः यया भवति सा भवति ज्ञानशक्तिः। केवलं जी स्वामी चरणम। ज्ञानशक्तिर्निगद्यते एवं भूतमिदं वस्तु भवत्तिति यदा पुनः जाता तदैव तद्वत् कुर्वति अत्र क्रिया उच्यते। तो सा एव ज्ञानशक्तिः यदानीम् एवं भूतं वस्तु भवतु तदानीं सा भवति क्रियाशक्ति। यत्र केवलं ज्ञप्तिमात्रं भवति घटः स्पष्टघटावभासः यथानीं भवति तत्र भवति ज्ञानशक्तिः। यत्र एवं स्यात् एवम् अर्थात् घटस्थाने जगति एवं भूतम् इदं वस्तु भवतु इति यदा पुनः जाता सा एव शक्तिः यदानीं ज्ञानशक्तिः तत्र घटस्थाने पटाभावः पटस्थाने घटाभावः इत्यादिवत् यदानीं घट एव न तु पटः इत्यादिवत् यदानीम् अध्यवसायिका शक्तिः तत्र एवं वस्तु इति यद्वा घटे सति तस्य जलाहरणादिकं कर्म अनेन क्रियते इत्यादि विधौ तत्र तद्वत् कुर्वत्यत्र सा एव शक्तिः क्रियाशक्तिः उच्यते। अत्र ज्ञानक्रिया इत्यादीनां केषाञ्चित् मते तत्र शैव परिभाषादौ अन्योन्य जन्यजनकत्वम् अपि स्वीक्रियते, किन्तु अत्र एका एव शक्तिः सा एव शक्तिः यदानीं ज्ञापयन्ती जगतः ज्ञापयति जगतीं तदानीं ज्ञानशक्तिः यदानीम् एवं भवतु इत्याकारका शक्तिर्भवति तदानीं सा एव क्रियाशक्तिः मन्यते। एवं सैषा द्विरूपापि पुनर्भेदैरनेकता एका एव स्वातन्त्र्यशक्तिः ज्ञानक्रियारूपेण तर्हि परमेश्वरः तत्र किं भवति सर्वदृक् क्रिया दृक्पदेन ज्ञानशक्तिः क्रियादिपदेन क्रियाशक्तिः एवं द्विरूपापि पुनर्भेदेन अनेकतां प्राप्नोति। अस्य अवान्तरभेदाः बहवः सन्ति अस्याः अवान्तरभेदापि सन्ति। अर्थोपादिवशाद्याति चिन्तामणिरिवेश्वरी यथा चिन्तामणिः एका एव चिन्तामणिः भवति यं हस्ते करदले धृत्वा जनः यं यं कामयति यं यम् इच्छां करोति सा इच्छा पूर्यते। तो सा एवं अर्थोपाधिवशात् चिन्तामणिरिव ईश्वरी तत्र तावत् समापन्नमातृभावा विद्यते। ज्ञानेच्छा दृक्क्रियात्मिका द्विधा विभक्ता अपि सा भगवती नवधा विभजति स्वात्मानं सैव पंचाशद्धा च मालिनी सा एव पंचाशद्वर्णविभूता मालिनी भवति। यत्र मालिनी इति यदि यत्र तु केवलं मातृका भवति द्विधा च नवधा द्विधा नाम अत्र द्विप्रकाराः भवति नवधा भवति और पंचाशद् द्विधा ज्ञानक्रियारूपिणी नवधा भवति ज्ञान इच्छा क्रिया चित परा और अन्यत् किं वर्तते वामा ज्येष्ठा रौद्री अंबिका इति रूपेण वा यद्वा नवाकृति अक्षरात्मिका अष्टवर्गात्मिका नवम हलक्षम् आदाय अष्टवर्गात् सा एव पंचाशद्धा च मालिनी सा एव एका भगवती एका एव स्वातंत्र्यशक्ति दृक्क्रियात्मिका सती द्विधा और सा एव तत्र भेदेन नवधा स्वात्मानं विभजति और सा एव नवधा विभक्ता शक्तिः पंचाशद रूपेण मालिनी यतो हि मालिनी विजय वार्तिकस्य प्रसंगः तत्र नादिफान्ता नरिरिलिरिधज दैन ओ बक खग इत्यादि रूपेण पंचाशत् वर्णात्मिका मालिनी रूपेण स्वात्मानं विभजति।
तो एकस्य परमेश्वरस्य स्वातन्त्र्यशक्तिः द्विक्रियात्मिका जाता, सा एव नवधा जाता, सा एव पंचाशद्वर्णात्मिका मालिनी रूपेण परिणता। बीजयोन्यात्मकाद् भिन्न द्विधा बीजं स्वरामता। तत्र बीजयोन्यात्मका बीजरूपेण भवति, बीजरूपः तत्र भिन्नात् भिन्नात् द्विधा बीजं स्वरामता। एक बीजयोन्यात्मकात् अकारम् आरभ्य क्षकारपर्यन्तं यद्वा हकारपर्यन्तं सकृत मात्रिकाः भवन्ति। तत्र बीजात्मका बीजात्मिका मात्रिका और अभिन्न योन्यात्मिका भवति मालिनी। अभिन्न भिन्न योनि मध्ये तु नादिफान्ता गलौ युगे तादिभिश्च स्मृता योनिर्नवधा वर्ग भेदतः। तो ककारादिभिः नववर्ग भेदता, नववर्गाः अष्टवर्गाः अकारादि क्षकारान्ताः और अकारादि क्षकारान्ता नववर्गा भवन्ति। ह क च ट त प य श हलक्षमण्डली हकार लकार शकारम् आहत्य भवति नवयोनि। प्रतिवर्ण विभेदेन शतार्धकिरणोज्ज्वला। एकैकस्य वर्णस्य 50 वर्णभेदः कथं भवति? तत्र अकारम् आरभ्य गण्यते। अस्य सूत्रं वर्तते अविश्रान्तं पत्युरगुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासी नाया स्फटिकदशदच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषम्। तो अकारम् आरभ्य अस्य आम्रेडनस्य विधानं वर्तते। तो एकैकं पदम् आरभ्य अविश्रान्तं पत्युरगुणगणकथाम्रेडन जपा जपा पुष्पच्छाया एवं संपूर्णं पठ्यते। तदनन्तरं पत्युरगुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। तो एनं कृत्वा ये मालापुच्छन्यायेन पुनः अविश्रान्तं पत्युर् इति यावत् एकः श्लोकः। तदनन्तरं पत्युर्गुणगणकथाम्रेडन जपा इत्यस्मादारभ्य पुनः तस्य अन्तिमपदं अन्तिम तस्य पदं यावत् भवति द्वितीयम्। तो एवं अस्य ये कति सन्ति पदा एवं आहत्य 37 भेदाः भवन्ति एकैकस्य। एवमेव एकैकं वर्णम् आदितः कृत्वा तस्य आम्रेडने कृते से ककारम् आरभ्य पुनः अहकारपर्यन्तं, खकारम् आरभ्य पुनः ये किं सर्पपुच्छन्यायेन ककारपर्यन्तम् एवम् एकैकस्य शतार्धकिरणोज्ज्वलाः प्रतिवर्णविभेदेन एवं भवन्ति। बीजमत्र शिवः शक्तिर्योनिरित्यभिधीयते वाचकत्वेन सर्वापि शक्तिश्च शस्यते। बीजः नाम शिवः, शक्तिर्नाम योनिः। शक्तिः योनिः त्रिकोणपर्यायः भवति। अच्छा, तदेवं या शक्तिर्जगद्धातुः शिवस्य समवायिनी कथिता सा ससुक्षोः शिवस्य इच्छात्वमास्थाय जगदात्मना स्फुरिता सती नाना नामरूपादिव्यपदेशं भजति वस्तुगत्या अभिन्नापि भेदमापद्यते। वस्तुगत्या तो अभिन्ना एव। तर्हि प्रोक्तम् अभिन्नयोनिमध्येस्तु नाधिफान्ता भिन्नयोनिमध्ये तु नादिफान्ता कलौ योगे। सा अभिन्ना सती अपि भिन्ना भेदमापद्यते। पुनश्च तनुक्रमोद्योगे मुख्या याश्च चतस्र ऊर्मयः परापश्यन्त्यादयः ताभिः संचितं संघट्टात्मना समरसीभूय अमलं निर्मलं नामरूपाधि विनिर्मुक्तम्। अत्र नामरूप नामः नाम शब्दः, रूपनाम अर्थः। तो शब्दार्थयोः उपाधि विनिर्मुक्तं चिन्मयं तद्विरूपं निरुत्तरं निष्कलं पदम् अवाप्य स्वात्ममात्रस्थित्या शुद्धजिनमात्रया विराजत इति भावः। जो बहुकृष्टं वर्तते बहुविवर्ज्य। जी स्वामी शरण। हाँ कृष्णं। यदि अस्माकं कक्षायां मालिनी विजयोत्तरं मध्येष्यत् 20तमे वर्षे तदानीं सुकरतया अवगतिः स्यात्। चित्स्वरूपायाः तस्याः अवरोहक्रमे नामरूपात्मजगदात्मना च स्फूर्तिः सैव तनुः तस्या क्रमः परापश्यन्त्यादिना अभिव्यक्ति। तत्र परापश्यन्ति मध्यमा वैखरी इति अवरोहक्रमः, आरोहक्रमः भवति मध्यमायां वैखर्यां मध्यमा पश्यन्त्यां पश्यन्ति
परायां पराच परमेश्वरेण अविनाभावभूता यद्वा सदाशिवक्षित्यन्तक्रमेण षट्त्रिंशद्धा प्रसरः अत्र शिवादिक्षित्यन्तक्रमेण षट्त्रिंशत् तत्र सदाशिव इति आदि इति उक्ते सति अत्र मन्ये सदाशिवादि इति पाठः समीचीनं स्यात् नो चेत् शिवादिक्षित्यन्तक्रमेण सदाशिव आदितः कृत्वा भवति किं भवति ईश्वरः और ईश्वराधस्तनीयाः भवन्ति शुद्धविद्या तदनन्तरं मायीयाः तो एवं षट्त्रिंशत् संख्या न सिद्ध्यति तो मन्ये शिवादि क्षित्यन्तक्रमेण शिवम् आदितः कृत्वा क्षितिपर्यन्तक्रमेण षट्त्रिंशत् धा प्रसरः शिवम् आहत्य भवति सप्तपञ्चकस्वभावः अर्थात खट्त्रिंशत् यदवा वस्तुपिण्डोण्डमुच्यते इत्युक्त्वा ये त्रिधा चतुर्विधं मण्डं भवति पार्थिव प्राकृत मायीय शाक्तभेदेन चतुर्विधो अण्डप्रवाह यदवा वर्णपदक्रम कलातत्त्वभुवनानां वाच्यवाचकभेदद्वयेन प्रविभागक्रमः अत्र क्रमः इति पदस्य क्रमः इति पदस्य त्रिविधो अर्थः अत्र कृतं तनुक्रमः और उद्योगमुख्यचतुरूर्मि संचितम् तो एवं प्रथमे परादिक्रमेण द्वितीयः शिवम् आरभ्य षट्त्रिंशत् तत्त्वात्मक प्रसरक्रमः और यद्वा वस्तुपिंडो अंडमुच्यते पार्थिव प्राकृत माया शाक्त भेदेन चतुर्विधो अंड प्रवाह तो पार्थिवं पार्थिवे भवति अत्र षट्त्रिंशत् तत्त्वानामपि चतुर्षु एव ये भवति समावेशः यद्वा वर्णपद मंत्रकला तत्त्वभुवनानां वाच्यवाचक भेदद्वयेन प्रविभागक्रमः वर्णपद मंत्रकला भवन्ति विमर्शाध्वा और तत्त्वभुवन कला तत्त्वभुवनानां भवति प्रकाशाध्वा इति नाम उभयोः प्रकाशाध्वा भवति वाचकः और वाच्यः और वर्ण विमर्शाध्वः भवति वाचकः तो वाच्यवाचकयोः अद्वयेन प्रविभागक्रमः इत्येवम् आदि तनुक्रमस्य उद्योगः परिज्ञेयः आदि तनुः भगवत्याः तनुक्रमस्य उद्योगः परिज्ञेयः दृष्टिता इति पाठभेदेपि दृष्टिरेव सृष्टिरिति रीत्या तत्र दृष्टितः दृष्टिः नाम दृष्टिर्भवति दृश्यं शरीरं यत्किमपि दृश्यजातं परमेश्वरेण इदङ्कारास्पदं यत्किमपि वर्तते यत्किमपि इदन्तायाम् अन्तर्भूतः अहंता प्रतियोगी इदङ्कारास्पदं यत्किमपि वर्तते तत्सर्वं परमेश्वरस्य दृश्यं भवति दृष्टित इति पाठभेदेपि दृष्टिरेव सृष्टिति नीत्या सृष्ट्यनुमुखाया एव शक्तिः सकाशात् सृष्टिप्रसारक्रमो अवगन्तव्यः अथ इदानीं विविधकालीनाम् आविर्भावप्रसङ्गे सर्वप्रथमं सृष्टिकाल्याः आविर्भावं प्रस्तुत्य तस्याः प्रवाह एव स्वातन्त्र्यं सर्वदा अनर्गलम् अन्योन्यमुखम् इति व्याकर्तुं प्रक्रमते इदानीं प्रथमे सृष्टि अस्य महाविनोहे किं वर्तते कालसङ्कर्षण्याः तत्र स्तवनं वर्तते क्रमस्तोत्रे लिखितं कौलार्णवानन्दघनोर्मिरूपामुन्मेषमेषो भयभाजयन्तः निलीयते नीलकुलालये यातां सृष्टिकालीं सततं नमः तो अत्र अनर्गलं केन अप्रतिरुद्धं स्वातन्त्र्येण यत् प्रवाहे स्वातन्त्र्यं भवति चितिस्वतन्त्रा विश्वसिद्धिहेतु स्वतन्त्रा केनापि अप्रतिहता अप्रतिरुद्धाः सा शक्तिः अनर्गलम् अन्योन्यमुखं व्याकर्तुम् अग्रे स्तूयते कालिदासेन एकमम्ब तव भावनावृतो द्वादशचिदं चुदूर्विडम्बरः एकमं बतो भात्यनावृतो द्वादशक्रमचिदूर्विडम्बरः सृष्टिकाल्युदम् उदयमेति यन्मुखे सृष्टिकाल्ये उदयमेति यन्मुखे
यः स्फुटो निरवधिर्निराश्रयः यः स्फुटो निरवधिर्निराश्रयः तत्र एक एव अनावृतः तव द्वादशक्रमः द्वादशात्मकाः यद्भवति दश द्वादशात्मकः चिदूर्मिडम्बरः विस्तरः भवत्याः तत्र समूहः भवति आवरणं मण्डलं भवति तत्र सृष्टिकार्युददमेति यन्मुखे ये तत् अस्य क्रमस्तोत्रे यत् लिखितं तस्यापि यत्र ये अस्य विचारः श्वः भविष्यति यस्फुटो निरवधिर्निराश्रय निराश्रयः स्वयं सर्वेषां सम्पूर्णस्य आश्रयभूता स्वतः यस्याः अन्यः कश्चित् आश्रयः नास्ति निराश्रयः निरवधिः सम्पूर्णं यस्मिन् समाविष्टं यस्य यस्य कश्चित् अन्यः आधारः नास्ति तद्भवति निरवधिः अवधिवर्ज्य सस्फुटः सृष्टिकाले काल्याः उदयम् इति तत्र एकत्वम् अनावृतत्वम् और तस्य द्वादश विधाः प्रसरः चिदूर्मिडम्बरः तत्र स्थिति सृष्टिकार्योदयमेति यन्मुखे यस्य मुखे सृष्टिकाल्याः उदयं भवति सृष्टिकाल्या उदयं नाम सृष्टिः सृष्टिस्थितिः सृष्टिसंहारः सृष्टि अनाख्या एवं त्रिविधं चतुर्विधम् अस्य एकैकस्य सृष्टिस्थितिलय इत्यादीनाम् एकैकस्य त्रिः चतुः कृत्वा तत्र कति भवन्ति द्वादश भवन्ति न वा भवन्ति स्वामी। स्थिति इत्यस्यापि स्थितिलयः इति अनाख्या स्थिति अनाख्या एवं संहारस्य संहारसृष्टि संहारस्थिति संहार अनाख्या एवं एकैकस्य चतुर्भेदं कृत्वा भेदे सति कति भवन्ति द्वादशक्रमः यस्फुटो निरवधिर्निराश्रयः मुखं नाम अत्र मुखम् अत्र उपलब्धिस्थानम् एव स्यात् अत्र यद्यपि अत्र किमपि अस्य अपरोप्यर्थः आगमशास्त्रसम्मतम् अर्थः अत्र कृतं द्वादश इत्यस्य प्रमातारं कर्ततो विकसितम् अपि रूपं करेति एभिरेव शक्तीनां भेदद्वाशके शक्तीनां द्वादशभेदात्मकं यत् व्यस्तसमस्तलोकव्यवहारः नितरां समभिप्रचाल्यते एकैव संविदरूपा काली स्वस्वातन्त्र्यमहिमना मानमेयमातृरूपत्रिपुट्यां द्वादशधा भासते अधस्तस्याः संज्ञा भिन्नभिन्ननामभिर्भिद्यते तो अस्य विचारः यत्र लिख्यते कौलार्णवानन्दघनोर्मिरूपां मुन्मेषमेषो भयभाजमन्तः निलीयते नीलकुलालये वा तां सृष्टिकालीं सततं नमामि काली की भगवत्या नाम्नो निर्वचनं विभिन्नतन्त्रेषु दृश्यते अत्र सृष्टि इत्यादिषु कालकर्षणात् इति भवति कालसङ्कलनात् काली कालग्रासं करोति कालकर्षिणी नाम अणुं उन्मनीतः समन्यां पाशजालात् समनी उन्मन्य सुमनीतः आकृष्य उन्मन्या त्रिकालातीते कालानवच्छिन्ने कालावच्छिन्नात् कालानवच्छिन्ने आकृष्य कालानवच्छिन्ने स्थापयति इति कालकर्षिणी सा एव अत्र मुख्यप्रतिपाद्या भवति अस्य चिदगणचन्द्रिकायाः ओम नमो अहं पदार्थाय लोकानां सिद्धि हेतुवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घन स्वात्म परमात्मा नारायण